अस्तु वयं कृपया सर्वे म्यूट् कुर्वन्तु। तर्हि कुत्र गन्तव्यम् msp.ac.in अत्र गन्तव्यम्। पश्यन्तु मुक्तस्वाध्यायपीठं सेंट्रल संस्कृत यूनिवर्सिटी सर्वम् आगतम्। अत्र लिखितमस्ति एडमिशन ओपन फॉर सेशन जुलाई 2024 निमित्तं सेशन इदानीम् आरब्धमस्ति। संस्कृतभाषायाः शास्त्राणां च अध्ययनाय आन्तर्जालिकाः पाठ्यक्रमाः। एतस्य कः अर्थः? संस्कृतभाषायाः अध्ययनम् इच्छति अत्र आगच्छतु। संस्कृतशास्त्राणाम् अध्ययनम् इच्छति अत्र आगच्छतु। पाठ्यक्रमः कीदृशः? आन्तर्जालिकः। आन्तर्जालिकः इत्युक्ते अन्तर्जालेन क्रियते, ऑनलाइन, सर्वमपि ऑनलाइन अस्ति। ऑनलाइन एडमिशन, ऑनलाइन क्लासेस, ऑनलाइन एग्जाम, सर्वमपि ऑनलाइन अस्ति। विशिष्य क्लासेस ऑनलाइन विथ वीडियो रेकॉर्डिंग विथ रेकॉर्डेड सेशन सर्वमपि अत्र व्यवस्थिततया अस्ति। इदानीं वयं के पाठ्यक्रमाः सन्ति इति पश्यामः। अत्र अस्ति एडमिशन इति अस्ति। अत्र गन्तव्यम्। अत्र गच्छामः चेत् आहत्य मुक्तस्वाध्यायपीठे 45 पाठ्यक्रमाः सन्ति। 45 पाठ्यक्रमाः सन्ति। पश्यन्तु, सब्जेक्ट वाइज पाठ्यक्रमाः सन्ति। फिल्टर सब्जेक्ट वाइज इति अस्ति खलु वामतः। तत्र संस्कृतभाषा, व्याकरणं, साहित्यं, काव्यानि, दर्शनं, ज्योतिषं, वास्तु, नैतिकशिक्षणं, पत्रकारिता, भारतीय ज्ञान परंपरा, इदानीं नूतनम् आगतम् IKS इंडियन नॉलेज सिस्टम, भारतीय ज्ञान परंपरा, पाली भाषा, प्राकृत भाषा, एवं विधाः पाठ्यक्रमाः सन्ति। पुनः वयं कैटेगरी वाइज यदि पश्यामः, सर्टिफिकेट प्रोग्राम्स, एडवांस सर्टिफिकेट, डिप्लोमा, एडवांस डिप्लोमा, प्रोफिशिएंसी डिप्लोमा, इंटरमीडिएट प्रोग्राम्स, ग्रेजुएट प्रोग्राम्स, मास्टर प्रोग्राम्स, शॉर्ट टर्म प्रोग्राम्स इति अस्ति। इदानीम् अस्माकं कृते यदि वयम् एकं पाठ्यक्रमं पश्यामः, यथा चिन्तयतु तत्र कोड अपि अस्ति। P001, P003, P004, P005 एवं 45 पर्यन्तम् अस्ति। वयं किमपि एकं पाठ्यक्रमं पश्यामः। एकं पाठ्यक्रमम् अस्ति, एकः पाठ्यक्रमः अस्ति, चिन्तयतु एडवांस्ड डिप्लोमा इन संस्कृत लैंग्वेज, डिप्लोमा इन संस्कृत लैंग्वेज। तत्र पश्यतु किं किम् अस्ति। डिप्लोमा इन संस्कृत लैंग्वेज इत्यत्र यदि वयम् अत्र क्लिक् कुर्मः, डिप्लोमा इन संस्कृत लैंग्वेज उपरि क्लिक् कुर्मः, तर्हि एवं तस्य दर्शनं भवति। आरम्भे msp.ac, AC सत्यम्, AC, A and C, yes, AC, msc.ac, then the in msp.ac.in. जी ओके। अत्र पश्यन्तु, आरम्भे एव अस्ति लर्निंग आउटकम्स। वयम् अत्र प्रवेशं स्वीकुर्मः चेत् के विषयाः ज्ञास्यन्ते। क्लैरिटी एंड यूजेस स्किल्स ऑफ संधि समास कारकाणि। अभी तक हम लोग संधि समास कारक के बारे में कुछ नहीं पढ़े। कारक के बारे में थोड़ा तो पढ़े हैं, लेकिन संधि समास जो मेन पार्ट है, व्याकरण का हो, भाषा का हो, वो नहीं पढ़े, वो भी इसमें पढ़ेंगे। एबिलिटी ऑफ मेकिंग अन्वय एंड अंडरस्टैंडिंग सिंपल श्लोकास, श्लोकान् पठितवन्तः अत्रापि अस्ति, किन्तु भिन्न भिन्न श्लोकाः सन्ति। ट्रांसलेशन एबिलिटी ऑफ सिंपल आइडियाज फ्रॉम अदर लैंग्वेज टू संस्कृत फ्लुएंटली, अनुवाद क्षमता वर्धते। Practical knowledge of some essential components of language required for understanding Sanskrit text composed in the form of shlokas. श्लोके विविध पदानि भवन्ति। विविध पदानि इत्युक्ते वयं यत् पठितवन्तः तानि अपि भवन्ति, यत् न पठितवन्तः तानि अपि भवन्ति। तर्हि श्लोके विद्यमानानां सर्वेषां पदानाम् एकैकस्य पदस्य विस्तरेण परिचयः अत्र भविष्यति। Clarity in important components of language structure and usage of तद्धितान्तः,
कृदन्ताः स्त्रीप्रत्ययाः निजन्ताः। निजन्ताः किञ्चित् वयं पठितवन्तः, किन्तु स्त्रीप्रत्ययाः कृदन्ताः तद्धितान्ताः इति वयं न पठितवन्तः। One can improve communication skills in Sanskrit and can build up ability to understand original Sanskrit texts like Bhagavad Gita, Ramayana, etc. through this program. इदानीं तस्य दक्षिणतः पश्यतु, फीस् अस्ति, शुल्कं कियत् देयं। यदि भारतीयः अस्ति तर्हि 3000, यदि सार्क मध्ये अंतर्भवति तर्हि 5500, यदि नॉन सार्क मध्ये अंतर्भवति तर्हि $225। इदानीं पश्यतु एलिजिबिलिटी किम् अस्ति। एलिजिबिलिटी अर्हता का, स्टडी ऑफ संस्कृतावगाहिनी और द्वितीय दीक्षा। वयं सर्वे द्वितीय दीक्षां पठितवन्तः, तर्हि वयं सर्वेपि अत्र अर्हाः। Having practical knowledge of using context of Ditya Diksha, that is Vibhaktayah, Ajantaha, Halantaha, Shatrisanach Lakaraha, Atmanepadinaha, Parasmaipadinaha, Lakareshwapi, Kartari Karmani Bhave Prayogaha, Vishesha Visheshana Bhavaha, Sankhya Sankhya Shabdaha, and ability of speaking in simple Sanskrit. एतद् बहु अनिवार्यं। सरल संस्कृतेन सम्भाषणस्य क्षमता स्यात्। एलिजिबिलिटी, स्क्रूटिनी, scrutiny will be held through oral test cum counseling session. इदानीं भवद्भिः किं करणीयं, भवन्तः आरम्भे साइन अप कुर्वन्ति, समग्र विवरणं पूरयन्ति, पूरयित्वा अग्रे डॉक्युमेंट्स अपलोडिंग कुर्वन्ति, पाठ्यक्रमचयनं कुर्वन्ति, पुनः सबमिट कुर्वन्ति। इदानीं शुल्कं न देयं, फीस् इदानीं न दातव्यं। कदा दातव्यं, भवताम् आदौ कौन्सिलिंग भविष्यति। कौन्सिलिंग इत्युक्ते भवद्भिः कौन्सिलिंग सेशन् चेतव्यम्। अहम् अस्मिन् समये कौन्सिलिंग इच्छामि, तर्हि अस्माकं शिक्षकः तस्मिन् समये उपलब्धः भविष्यति, सः भवतां कौन्सिलिंग स्वीकरिष्यति। कौन्सिलिंग समये संस्कृतं जानाति वा न वा, एलिजिबिलिटी अनुगुणं विषयज्ञानम् अस्ति वा न वा इति परीक्षणं करिष्यति। तदा यदि सः अस्माकम् अध्यापकः चिन्तयति ओ एषः महोदयः संस्कृतेन सम्यक् भाषते, तर्हि अड्मिशन् निमित्तं सः पर्मिशन् दास्यति। अड्मिशन् निमित्तं पर्मिशन् दास्यति, तदा गत्वा पुनः लागिन् कृत्वा शुल्कं देयम्। एवं प्रक्रिया अस्ति। पुनः अत्र औट्कम्स् एव अस्ति। डॉक्युमेंट्स रिक्वायर्ड फॉर रजिस्ट्रेशन, mandatory ID. Can we know the list of books available and can we order them? महोदय ऑर्डर न देयं, वयमेव पुस्तकानि प्रेषयिष्यामः। We will send the books, study materials. But suppose I don't want to join the course and I want to read some books, is it possible? Yes, possible. स्वीकर्तुं So शक्यते। how that can be done then? अस्माकं विश्वविद्यालये ऑनलाइन पुस्तक क्रेतुं पोर्टल अस्ति, ऑनलाइन पोर्टल, ततः। So counseling in What is that portal, sir, for this one ordering books? अहं सूचयामि महोदय, सूचयिष्यामि। महोदय मम मोबाइल मध्ये तावत् डेटा नास्ति, इत्युक्ते पवन विश्वजीत महोदयस्य भाषणानन्तरं सर्वे प्रश्नान् पृच्छन्तु, तस्मिन् समये अहं रेकॉर्डिंग स्थगनं करिष्यामि। इदानीं रेकॉर्डिंग कुर्वन् अस्मि अहम्। सम्यक्। तर्हि मैंडेटरी प्रूफ किम् अस्ति? आईडी प्रूफ आवश्यकं, कॉपी ऑफ आधार कार्ड अथवा पासपोर्ट अथवा सर्टिफिकेट इश्यूड बाय स्कूल, reputed organization or any document issued by government department in photo is shown. Okay. Optional, copy of documents related to academic qualification. यत्र academic यथा चिन्तयतु संस्कृत द्वितीयदीक्षा पाठ्यक्रमस्य किमपि एकं दातव्यं, तर्हि अस्माकं यदस्ति तद् दातुं शक्यते। अस्तु, इदानीं पश्यतु, तत्र किं कं विषयं वयं पठिष्यामः। तत्र सेमिस्टर् अस्ति, प्रथम सत्रार्धं फर्स्ट सेमिस्टर, द्वितीय सत्रार्धं सेकंड सेमिस्टर। प्रथम सेमिस्टर मध्ये संधि समासयोः परिचयः,
रचनानुवादः, तद्धितादिप्रत्ययान्तशब्दानां परिचयः प्रयोगश्च। तस्य पुनः विवरणमस्ति तद्धितान्तानां कृदन्तानां स्थिप्रत्ययान्तानां। सेकेण्ड् सेमिस्टर् मध्ये संक्षेपरामायणम्, अन्वयशिक्षणपुरस्सरं सदस्यश्लोकानाम् अध्ययनं, छन्दपरिचयः श्रुतबोधाधारेण, केषाञ्चन छन्दसां परिचयः बहु सम्यक् अस्ति। संस्कृतवाङ्मयस्य संक्षिप्तपरिचयः, अत्र 18 विद्यास्थानानां स्थूलपरिचयः। एते सर्वेपि पाठ्यक्रमाः, सर्वेपि कोर्सेस् क्रेडिट् कोर्सेस् सन्ति। क्रेडिट् पश्यतु, आहत्य अस्मिन् पाठ्यक्रमे 17 क्रेडिट्स् सन्ति। 17 17। तर्हि एवं यदि वयम् एकं पाठ्यक्रमं नुदामः तत्र एवं समग्रविवरणं लभ्यते, समग्रविवरणं लभ्यते। अहम् एकम् आग्रहं करोमि, भवन्तः अत्र पोर्टल् गत्वा समग्रम् एकवारं परिशीलयन्तु। इदानीम् अस्माकं कृते किम् उत्तमम् इति भवतां प्रश्नः अस्ति। अस्माकं कृते द्विविधं भवितुम् अर्हति, द्विविधं। ये चिन्तयन्ति अहम् इतोपि एकवारं भाषाध्ययनं करोमि, ते P003 संस्कृतभाषादक्षता डिप्लोमा इन् संस्कृत लैंग्वेज अत्र प्रवेशं कुर्वन्तु। इदानीं भवतः प्रश्नः भवति, इदानीं तु वयं डिप्लोमा एव पठितवन्तः, पुनः डिप्लोमा किमर्थम्? तत्र डिप्लोमा NFSC मध्ये डिप्लोमा आसीत्, एतत् डिप्लोमा अस्ति मुक्तस्वाध्यायपीठे MSB। अत्र पाठ्यक्रमभेदः अस्ति। तत्र द्वितीयदीक्षा आसीत्, अत्र तृतीयदीक्षा अस्ति। संक्षेपरामायणमस्ति, सन्धिसमासकारकादीनां परिचयः अस्ति, छन्दपरिचयः अस्ति, एवम् अनेके अन्ये विषयाः अपि सन्ति इति एकम्। तर्हि अस्माकम् एड्मिशन् मार्गद्वयम्, एकं तु वयं डिप्लोमा इन् संस्कृत लैंग्वेज पठितुं शक्नुमः P003। द्वितीयः मार्गः अस्ति, पश्यन्तु अत्र अस्ति खलु, व्याकरणं, साहित्यं, काव्यानि, दर्शनं, ज्योतिषं, वास्तु, नैतिकशिक्षणम् अस्माकं कृते नास्ति, बालानां कृते। बालकाः सन्ति, बालाः सन्ति, तेषां कृते नैतिकशिक्षणं, ज्येष्ठानां कृते न। अग्रे पत्रकारिता, भारतीयज्ञानपरम्परा, पाली, प्राकृत इति। इदानीं पश्यतु, अहं व्याकरणे अत्र क्लिक् करोमि, तर्हि व्याकरणस्य सर्वे पाठ्यक्रमाः अत्र दृश्यन्ते। सर्टिफिकेट प्रोग्राम इन व्याकरणशास्त्रं, डिप्लोमा इन व्याकरणशास्त्रं, एडवांस डिप्लोमा इन व्याकरणशास्त्रं, प्रोफिशिएंसी लेवल डिप्लोमा इन व्याकरणशास्त्रं, शास्त्री स्पेशलाइजेशन इन व्याकरणम्, आचार्य इज इक्वल टू MA स्पेशलाइजेशन इन व्याकरणं, पोस्ट ग्रेजुएट। एवं व्याकरणस्य 6 पाठ्यक्रमाः सन्ति। पश्यन्तु कियत् सिस्टमेटिक् अस्ति, क्रमशः एकम् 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 एकं समाप्य समग्र संस्कृतस्य अध्ययनं शक्यते। तर्हि वयं कुत्र प्रवेशं कर्तुं शक्नुमः? वयं केवलं सर्टिफिकेट प्रोग्राम इन व्याकरणशास्त्रम् इति प्रवेष्टुं शक्नुमः। यदि भवतां रुचिः व्याकरणे अस्ति तर्हि P001। तथैव साहित्यं, साहित्यस्यापि 6 पाठ्यक्रमाः, सर्टिफिकेट प्रोग्राम इन साहित्यं। काव्यं, काव्यस्य अपि 3 पाठ्यक्रमाः, सर्टिफिकेट प्रोग्राम इन संस्कृत काव्य। दर्शनं, दर्शनस्य एकः एव पाठ्यक्रमः, सर्टिफिकेट प्रोग्राम इन दर्शनशास्त्रं। ज्योतिषं, ज्योतिषस्य 5 पाठ्यक्रमाः। अत्र वयं कुत्र प्रवेष्टुं शक्नुमः? सर्टिफिकेट प्रोग्राम इन ज्योतिषशास्त्रं। तथैव वास्तु, सर्टिफिकेट प्रोग्राम इन वास्तुशास्त्रं। पत्रकारिता, जर्नलिज्म, संस्कृत सर्टिफिकेट प्रोग्राम इन संस्कृत जर्नलिज्म। IKS, सर्टिफिकेट प्रोग्राम इन इंडियन नॉलेज सिस्टम, तत्र एकः एव पाठ्यक्रमः अस्ति। पाली, पाली एलिमेंटरी कोर्स, पाली सर्टिफिकेट कोर्स। अत्रापि वयं पाली एलिमेंटरी कोर्स, यदि पाली पठितुम् इच्छामः तर्हि आरम्भतः पठनीयं, नूतनविषयः अस्ति। प्राकृत, तत्रापि प्राकृत परिचय पाठ्यक्रमः, प्राकृत एलिमेंटरी कोर्स। अस्माकं NFSC डिप्लोमा छात्राणां कृते विविधशास्त्राणां, विविधविषयाणां केवलं सर्टिफिकेट पाठ्यक्रमः एव योग्यः। अनन्तरं सर्वं तु डिप्लोमा चेत् पुनः तदस्ति वा, पूर्वतनम् अस्ति वा नास्ति इति पृच्छन्ति।
तत्र यदि योग्यता नास्ति तर्हि तत्र न गन्तुं शक्यते। अतः अहं चिन्तयामि भवन्तः आल् सर्टिफिकेट् प्रोग्राम्स् उद्घाटयन्तु। तत्र पश्यन्तु, सर्टिफिकेट प्रोग्राम इन संस्कृत लैंग्वेज, सर्टिफिकेट प्रोग्राम इन संस्कृत काव्य, सर्टिफिकेट प्रोग्राम इन व्याकरण शास्त्रम, सर्टिफिकेट प्रोग्राम इन ज्योतिष शास्त्रम, सर्टिफिकेट प्रोग्राम इन वास्तु शास्त्रम, सर्टिफिकेट प्रोग्राम इन साहित्यम, दर्शन शास्त्रम, IKS। अत्र प्रत्येकस्मिन् पाठ्यक्रमे भवन्तः नुदन्तु, नुत्वा पाठ्यक्रमे के विषयाः सन्ति, औट्कम्स् कीदृशम् अस्ति सर्वं पठित्वा अनन्तरं निर्णयं स्वीकुर्वन्तु। I have interest in साहित्य, तो साहित्ये सर्टिफिकेट प्रोग्राम इन साहित्य। I have interest about व्याकरण शास्त्रं, तर्हि सर्टिफिकेट्स प्रोग्राम इन व्याकरणे एडमिशन स्वीकरोतु, अथवा वास्तुशास्त्रे स्वीकरोतु, अथवा दर्शने स्वीकरोतु, अथवा IKS मध्ये स्वीकरोतु। किन्तु एकं चिन्तनीयं, मम लास्ट लक्ष्यं किम् अस्ति। अहम् आचार्यपर्यन्तं पठिष्यामि, MA पोस्ट ग्रेजुएशन पर्यन्तं। तत्र त्रयः विषयाः एव सन्ति, साहित्यं, व्याकरणं, ज्योतिषम्। अहं व्याकरणं पठिष्यामि वा, साहित्यं पठिष्यामि वा, ज्योतिषं पठिष्यामि इति भवतां सिद्धान्तः स्यात्, लक्ष्यं स्यात्। इदानीम् इतोपि एकः विषयः, एकः छात्रः पाठ्यक्रमद्वये एडमिशन् स्वीकर्तुं शक्नोति। स्पष्टं वा? एकस्मिन्नेव काले एकः अध्येता पाठ्यक्रमद्वये एडमिशन् स्वीकर्तुं शक्नोति। चिन्तयतु, अहं मम भाषाज्ञानम् अस्ति, अहं डिप्लोमा इन संस्कृत लैंग्वेज प्रवेष्टुम् इच्छामि। ओके, तर्हि एकं जातम्। इदानीं विषयस्य आधारेण अहं सर्टिफिकेट प्रोग्राम इन व्याकरणे प्रवेष्टुम् इच्छामि, तर्हि द्वितीयं जातं। मैक्सिमम 2 पाठ्यक्रमयोः वयं प्रवेशं स्वीकर्तुं शक्नुमः। एवम् एतस्य प्रक्रिया एवमस्ति, आरम्भे सैन् अप् करणीयं, सैन् अप् कुर्मः चेत् एवं सर्वं विवरणं पूरयतु इति वदति। विवरणे बहु सरलम्, अत्र जटिलं किमपि नास्ति। फर्स्ट नेम, लास्ट नेम, ईमेल ID, पासवर्ड, मोबाइल नंबर, व्हाट्सएप नंबर, पुनः एतत् पृच्छति, आर यू करेंटली स्टडिंग इन कैंपस, इन एनी कैंपस आदर्श संस्कृत महाविद्यालय ऑफ सेंट्रल संस्कृत यूनिवर्सिटी इन रेगुलर मोड। रेगुलर मोड इत्युक्ते ये छात्राः रेगुलर माध्यमेन पठन्ति, रेगुलर इत्युक्ते परिसरे स्थित्वा ते रेगुलर पाठ्यक्रमे पठन्ति, प्रतिदिनं विश्वविद्यालयं गच्छन्ति, निर्दिष्टसमये विश्वविद्यालयं गच्छन्ति। अस्माकं तु ऑनलाइन आसीत्, रेगुलर मोड न आसीत्। तर्हि तथा अस्ति चेत् येस् नो करणीयं। यदि तथा कोऽपि अस्ति, येस् करोतु। वयं सर्वे तथा न स्मः, अतः नो करणीयं। सिलेक्ट योर रेसिडेंसी। I am residing in India, I am residing in other SAARC and South Asian and Southeast countries, I am residing in non-SAARC countries। भारते वसन्ति, अत्र क्लिक् कुर्वन्तु। अस्तु, एतद् समापनीयम्। अनन्तरम् ईमेल वेरिफिकेशन् भवति। पुनः तदग्रे एकवारम् अहं कृत्वा दर्शयामि। PISWAJIT PRAMANIK, लास्ट नेम खलु, PRAMANIK, ईमेल, पासवर्ड किमपि एकं निर्मातु, मोबाइल नंबर, व्हाट्सएप नंबर, नो, तर्हि sign up। user is already exist with this email, you don't need to create any an account again, please try to log in। ओके, तर्हि अहम् एकवारं प्रयत्नं कृतवान्, अतः एवं दर्शयति। तर्हि ईमेल ID परिवर्तयामः। ईमेल ID केपि एकं ददामि, MSNFSC, let's use in sign up। Please wait, we are creating an account is created and we have sent a verification mail
to your given email ID. Please check your email and verify your email ID and then log in. तर्हि ईमेल वेरिफिकेशन् इतः परं भविष्यति. ईमेल पश्यामः कुत्र महोदय कृतं. हा महोदय अहं मस्कट् नगरे निवसामि. हा अहं भारतस्य सिटिजन् means which option we भारत have to choose सिटिजन्शिप् for अस्ति. last one? हा For sign up, last one. Means I am in Bharti residing like that. अस्तु अस्तु. तत्र किं करणीयं, भवत्याः यदि यत्र वसति तत्रैव करोतु. स्पष्टं वा? Means यत्र first भवती option. वसति, यत्र भवती वसति तत्रैव करोतु. मीन्स साइन अप में जो लास्ट ऑप्शन है उसमें मुझे कौन सा भरना चाहिए? 1 2 3 3 ऑप्शन थे ना. एकक्षणं मैं दिखाता हूँ. पश्यतु अत्र मेल् आगतं. कन्फर्म् युर् ईमेल, वेल्कम् टु मुक्तस्वाध्यायपीठं. तर्हि कन्फर्म् ईमेल कर्तुम् अत्र ईमेल अत्र क्लिक् कर्तव्यं. क्लिक् कुर्मः चेत् लागिन् ऐ डी पृच्छति. लागिन् ऐ डी MSP, पास्वर्ड् इदानीं दत्तवान्. इदानीं लागिन् नौ. पुनः लागिन् कर्तव्यम्. MSP नौ NFSC. इदानीं पश्यतु. तर्हि मम अकौण्ट् क्रियेट् जातम्. admission process from P003 to P040 admission process for Acharya and Shastri. तर्हि अत्र कोड् नम्बर् वदति. P003 तः P040 पर्यन्तम् अड्मिशन् स्वीकर्तव्यं चेत् अत्र, नो चेत् आचार्यशास्त्री चेत् अत्र. इदानीम् अहं मम प्रोफैल् निर्मामि. आदौ प्रोफैल् निर्मातुम् एतत् सर्वं तु अस्ति. इदानीं पश्यतु, पाठ्यक्रमचयनं कर्तव्यम्. अहं डिप्लोमा इन् संस्कृत लैंग्वेज अत्र प्रविशामि. एवं करणीयं. पश्यतु, ऐड टू कार्ट् इति गन्तव्यम्. ऐड टू कार्ट्, गो टू कार्ट्. इदानीम् एतत् जातं. कार्ड् मध्ये योजनम् अभवत्. स्टेप 1 किमस्ति? कंप्लीट योर प्रोफाइल. स्टेप 2 अपलोड योर डॉक्यूमेंट्स. स्टेप 3 बुक डेट and time slot for admission counseling. अस्तु. go to profile गच्छामः चेत् Sir, are you going to keep the group intact or you will abolish that? महोदय अहं न अवगतवान्. No, whatever group is there now, suppose I want to send some message or make some query, I can make on that group, and those who know, they answer. That facility will still be available or you will close that? अवेलेबल अस्ति. Because we can ask queries among ourselves, you know. चिन्ता नास्ति. भवान् मां पृच्छतु. चिन्ता नास्ति. अत्र पश्यतु, समग्र विवरणं पूरणीयं. पूरयित्वा गो टू कार्ट्, अपलोड डॉक्यूमेंट्स मध्ये सर्वविधं डॉक्यूमेंट्स अत्र पूरणीयम्. अनन्तरं तद् टाइम स्लॉट बुकिंग कर्तव्यम्. वयं डॉक्यूमेंट्स अपलोडिंग विना अत्र टाइम स्लॉट बुक कर्तुं न शक्नुमः. अर्थात् डॉक्यूमेंट्स अपलोडिंग अनिवार्यम् अस्ति. अस्तु. तर्हि एतावत् पर्यन्तं विषयः स्पष्टः. इदानीं भवन्तः वदन्तु, भवतां कोऽपि प्रश्नः अस्ति वा? Sir, I am interested in advanced Vyakaranam.